Just see the meaning also. A devotee who faithfully engages in the worship of the deity in the temple, but does not behave properly towards other devotees or people in general, are called as Prakrita Bhakta, a materialistic devotee, and is considered to be in lowest position. Let us learn line by line. Archayam eva haraye. Pujam ya shraddhaye hate. Not yevate, ye hate. Na tad bhakteshu chanyeshu. Sabhakta prakrita smritaha. दो लाइन. अर्चायाम एव हरये पूजाम यश श्रद्धये. वेट ब्रेक हो गया मेरा. देखो दो लाइन एक साथ. अर्चायाम एव हरये पूजाम य श्रद्धये हते. न तद्भक्तेषु चान्येषु सभक्त प्राकृत स्मृतः. पूरा श्लोक. अर्चायाम एव हरये पूजाम यश श्रद्धये हते. न तद्भक्तेषु चान्येषु सभक्त प्राकृत स्मृतः. Now we will learn in the tune, which is normal Bhagavad Gita. Archayam eva haraye. Archayam eva haraye. Pujam yashraddhaye hate. Pujam yashraddhaye hate. Na tad bhakteshu chanyeshu. Na tad bhakteshu chanyeshu. Sabhakta prakrita smritaha. Sabhakta prakrita smritaha. दो लाइन एक साथ. अर्चायाम एव हरये पूजाम यश्रद्धये हते. अर्चायाम एव हरये पूजाम यश्रद्धये हते.
न तद्भक्तेषु चान्येषु सभक्तप्राकृतस्मृतः न तद्भक्तेषु चान्येषु भक्तप्राकृतस्मृतः न तद्भक्तेषु चान्येषु सभक्तप्राकृतस्मृतः न तद्भक्तेषु चान्येषु भक्तप्राकृतस्मृतः श्लोक अर्चायाम् एव हरये पूजां यश्रद्धये हते न तद्भक्तेषु चान्येषु सभक्तप्राकृतस्मृतः One more time. अर्चायाम् एव हरये पूजां यश्रद्धये हते न तद्भक्तेषु चान्येषु सभक्तप्राकृतस्मृतः Chapter 3 Liberation from the Illusory Energy 11.3.21 Let us learn word by word. Tasmat Gurum prapadyeta jigyasuhu shreyaha uttamam sabde parecha nishtanam brahmani upashama ashrayam. Let us see the translation. Therefore, any person who seriously desires real happiness must seek a bona fide spiritual master and take shelter of him by initiation. The qualification of the bona fide guru is that he has realized the conclusions of the scriptures by deliberation and is able to convince others of these conclusions. Such great personalities who have taken shelter of the Supreme Godhead, leaving aside all material considerations, should be understood to be bona fide spiritual masters. Let us learn the shloka line by line. Tasmad gurum prapadyeta Tasmad gurum prapadyeta Jignasu Shreya Uttamam. Shabde Parecha Nishnatam Brahman Yupasamashrayam. Brahman Yupashamashrayam. Brahman
ब्रह्मण्युपसमाश्रयम् ब्रह्मण्युपसमाश्रयम् तस्मात् गुरुं प्रपद्येत जिज्ञासु श्रेय उत्तमम् तस्मात् गुरुं प्रपद्येत जिज्ञासु उत्तमम् शब्दे परे च निष्णातं ब्रह्मण्युपसमाश्रयम् शब्दे परे श्रेयम् पूरा श्लोक तस्मात् गुरुं प्रपद्येत जिज्ञासु श्रेय उत्तमम् शब्दे परे च निष्णातं ब्रह्मण्युपसमाश्रयम् तस्मात् गुरुं प्रपद्येत जिज्ञासु श्रेय उत्तमम् शब्दे परे च निष्णातं ब्रह्मण्युपसमाश्रयम् Let us learn line by line in the tune, same tune. Tasmat gurum prapadyet. तस्मात् गुरुं प्रपद्येत Tasmat gurum prapadyet. तस्मात् गुरुं प्रपद्येत Jignasu shreya uttamam. जिज्ञासु श्रेय उत्तमम् Jignasu shreya uttamam. जिज्ञातेषु श्रेय उत्तमम् शब्दे परे च निष्णातम् शाब्दे परे च निष्णातम् शब्दे परे च निष्णातम् शाब्दे परे च निष्णातम् ब्रह्मण्युपसमाश्रयम् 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 तस्मात् गुरुं प्रपद्येत जिज्ञासु श्रेय उत्तमम् तस्मात् गुरुं प्रपद्येत जिज्ञासु श्रेय उत्तमम् तस्मात् गुरुं प्रपद्येत जिज्ञासु श्रेय उत्तमम् तस्मात् गुरुं श्रेय उत्तमम् शब्दे परे च निष्णातं ब्रह्मण्युपसमाश्रयम् शाब्दे परे च निष्णातं ब्रह्मण्युपसमाश्रयम् शब्दे परे च निष्णातं ब्रह्मण्युपसमाश्रयम् शाब्दे परे च निष्णातं ब्रह्मण्युपसमाश्रयम् तस्मात् गुरुं प्रपद्येत जिज्ञासु श्रेय उत्तमम् शब्दे परे च निष्णातं ब्रह्मण्युपसमाश्रयम् तस्मात् गुरुं श्रेय शाब्दे परे च निष्णातं ब्रह्मण्युपसमाश्रयम् तस्मात् गुरुं प्रपद्येत जिज्ञासु श्रेय उत्तमम् शब्दे परे च निष्णातं ब्रह्मण्युपसमाश्रयम् तस्मात् गुरुं प्रपद्येत शाब्दे परे च निष्णातं ब्रह्मण्युपसमाश्रयम् Next verse. Next chapter, chapter 5. Narada concludes his teaching. अरे क्या हो गया? To Vasudeva. 11.5.2. Shri
चमस उवाच चमस उवाच उवाच हरे कृष्ण मुख चल रहे मुख मुख बाहु बाहु ऊरु ऊरु पादेभ्यः पादेभ्यः पुरुषस्य पुरुषस्य आश्रमैः आश्रमैः सह सह चत्वारः चत्वारः यज्ञेरे यज्ञे वर्णाः वर्णाः गुणैः गुणैः विप्र आदयः विप्र आदयः पृथक्. पृथक्. Let us see the translation. Sri Chamasa said, each of the four social orders headed by the Brahmanas was born through different combinations of the modes of nature from the face, arms, thighs, and feet of the Supreme Lord in his universal form. Thus, the four spiritual orders were also generated. Let us learn. Mukha Bahur Padebhyaha. Purushasyaashramai sah. A compound word है पुरुषस्याश्रमै सह. चत्वारो जज्ञिरे वर्णाः गुणैर्विप्रादय पृथक्. दो लाइन. मुख बाहुरुपादेभ्यः पुरुषस्याश्रमै सह. चत्वारो जज्ञिरे वर्णाः गुणैर्विप्रादय पृथक्. चत्वारो पृथक्. Entire shloka. मुखबाहुरुपादेभ्यः पुरुषस्याश्रमै सह. चत्वारो जज्ञिरे वर्णाः गुणैर्विप्रादय पृथक्. मुखबाहुरुपादेभ्यः पुरुषस्याश्रमैः सह. चत्वारो जज्ञिरे वर्णाः विप्रदयाः पृथक्. Let us learn in the tune. Shri Chamasa Uvacha. Mukha Bahurupadebyah. Mukha Bahurupadebyah. Purushasyaashramai sah. पुरुषस्याश्रमै सह. चत्वारो जज्ञिरे वर्णाः चत्वारो जज्ञिरे वर्णाः गुणैर्विप्रादय
गुणैर्विप्रादय पृथक् गुणैर्विप्रादय गुणैर्विप्रादय पृथक् मुखबाहुरुपादेभ्यः पुरुषस्याश्रमैः सह मुखबाहुरुपादेभ्यः पुरुषस्याश्रमैः सह चत्वारो जज्ञिरे वर्णाः गुणैर्विप्रादय पृथक् चत्वारो जगन्ते वर्णाः गुणैर्विप्रदय पृथक् चत्वारो जज्ञिरे वर्णाः गुणैर्विप्रादय पृथक् चत्वारो जगन्ते वर्णाः गुणैर्विप्रदाय पृथक् मुखबाहुरुपादेभ्यः पुरुषस्याश्रमैः सह चत्वारो जज्ञिरे वर्णाः गुणैर्विप्रादय पृथक् मुखबाहुरुपादेभ्यः पुरुषाश्रमैः सह चत्वारो वर्णाः गुणैर्विप्रदाय पृथक् मुखबाहुरुपादेभ्यः पुरुषस्याश्रमैः सह चत्वारो जज्ञिरे वर्णाः गुणैर्विप्रादय पृथक् मुखबाहुरुपादेभ्यः पुरुषाश्रमैः सह चत्वारो जगन्ते वर्णाः गुणैर्विप्रदाय पृथक् Verse 11.5.3 यः येषां पुरुषं साक्षात् आत्मप्रभवम् ईश्वरं न भजन्ति अवजानन्ति स्थानात् भ्रष्टाः पतन्ति अधः. If any of the members of the four varnas and four ashramas fail to worship or intentionally disrespect the personality of Godhead, who is the source of their own creation, they will fall down from their position into a hellish state of life. Let us learn line by line. Ya yesham purusham shakshad atma prabhavam ishwaram na bhajantyabhajananti thanat bhrashta patantyadaha. दो लाइन. य येषां पुरुषं साक्षात्
आत्म प्रभवम ईश्वरम येषां पुरुषं साक्षात् प्रभवम् आत्मप्रभावम् ईश्वरम् न भजन्त्यवजानन्ति स्थानाद् भ्रष्टा पतन्त्यदः न भजन्त्यवजानन्ति तानात् प्रदष्टात् आदः येषां पुरुषं साक्षात् आत्मप्रभवम् ईश्वरं न भजन्त्यवजानन्ति स्थानाद् भ्रष्टा पतन्त्यदः येषां साक्षात् प्रभवम् ईश्वरम् न भजन्त्यवजानन्ति तादानात् अधः येषां पुरुषं साक्षात् येषां पुरुषं साक्षात् येषां पुरुषं साक्षात् येषां पुरुषं साक्षात् आत्मप्रभवम् ईश्वरम् ईश्वरम् आत्मप्रभवम् ईश्वरम् आत्मप्रभवम् ईश्वरम् न भजन्त्यवजानन्ति न भजन्त्यवजानन्ति न भजन्त्यवजानन्ति न भजन्त्यवजानन्ति स्थानाद् भ्रष्टा पतन्त्यदः तानात् भ्रष्टा पतन्त्यतः स्थानाद् भ्रष्टा पतन्त्यदः येषां पुरुषं साक्षात् आत्मप्रभवम् ईश्वरम् पुरुषं साक्षात् आत्मप्रभवम् ईश्वरम् येषां पुरुषं साक्षात् आत्मप्रभवम् ईश्वरम् येषां पुरुषं साक्षात् आत्मप्रभवम् ईश्वरम् न भजन्त्यवजानन्ति स्थानाद् भ्रष्टा पतन्त्यदः न भजन्त्यवजानन्ति स्थानात् भ्रष्टा पतन्त्यदः श्लोक येषां पुरुषं साक्षात् आत्मप्रभवम् ईश्वरम् न भजन्त्यवजानन्ति स्थानाद् भ्रष्टा पतन्त्यदः येषां पुरुषं साक्षात् आत्मप्रभवम् ईश्वरम् भजन्त्यवजानन्ति पतन्त्यतः येषां पुरुषं साक्षात् आत्मप्रभवम् ईश्वरम् न भजन्त्यवजानन्ति स्थानाद् भ्रष्टा पतन्त्यदः येषां पुरुषं साक्षात् आत्मप्रभवम् ईश्वरम् आज सीखा हुआ श्लोक एक बार रिवीजन होगा मेरे से। हरे कृष्णा प्रभु जी, आई हैव अ डाउट प्रभु जी। नहीं, डाउट बाद में, पहले ये खत्म करें। ओके प्रभु जी। So revision of the shlokas. नहीं, इसके ऊपर है 11.5.3 लिखता है पहला और 21 11.2.47
2.47 ले लो माताजी. Yes. I will be now reciting the shlokas learned today. All of you listen with attention. 11.2.47. Archayam eva haraye पूजां यश्रद्धये हते न तद्भक्तेषु चान्येषु सभक्तप्राकृतस्मृतः. 11.3.21. तस्मात् गुरुं प्रपद्येत जिज्ञासुश्रेय उत्तमम् शब्दे परे च निष्णातं ब्रह्मण्युपशमाश्रयम्. 11.5.2. श्री चमस उवाच मुखबाहुरुपादेभ्यः पुरुषस्याश्रमैः सह चत्वारो जज्ञिरे वर्णाः गुणैर्विप्रादय पृथक्. 11.5.3. ययेषां पुरुषं साक्षात् आत्मप्रभवम् ईश्वरं न भजन्त्यवजानन्ति स्थानात् भ्रष्टा पतन्त्यतः. Repeat after me. Hare Krishna, Hare Krishna, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Krishna, Krishna, Hare Hare, Hare Rama, Hare Rama, Hare Rama, Hare Rama, Rama Rama, Hare Hare.